प्राचेतसस्तु भगवन्नपरो हि दक्षः त्वस्यैवनं व्यजितसर्गविवृद्धिकामः आविर्बभूविथ तदालसदष्टबाहुः तस्मै वरं ददित चां च वधूमसिग्नीम् तस्यात्मजास्मयुतमीश पुनः सहस्रम् श्रीनारदस्य वचसा तव मार्गमापुः नैकत्र वासमृषये समुमोच शापम् भक्तोत्तमस्तु ऋषिरनुग्रहमेव मेने षष्ट्या ततो दुहितृभिः सृजतः कुलौघान् दौहित्रसूनुरततस्य स विश्वरूपः त्वस्तोत्रवर्मितमपमजापयदिन्द्रमाजो देवत्वदीयमहिमा खलु सर्वजैत्रः प्राक्षूरसेन विषये किल चित्रकेतुः पुत्राग्रही नृपतिरङ्गिरसः प्रभावात् लब्धैकपुत्रमथ तत्र हते सपत्नी सङ्गैरमुह्यदवशस्तव माययासौ त्वं नारदस्तु सममङ्गिरस दयालुः सम्प्राप्य तावदुपदर्श्य जुतस्य सीवम् कस्यास्मि पुत्र इति तस्य गिरा विमोहम् त्यक्त्वा त्वदर्शनविदो नृपतिन्ययुङ्क्तम् स्तोत्रं च मन्त्रमपि नारदतोऽथ लब्ध्वा स्तोषाय शेषवपुषो ननु ते तपस्यन् विद्याधराधिपतितां स हि सप्तरात्रे लब्ध्वाप्यकुण्ठमतिरन्वभजद्भवन्तम् तस्मै मृणालधवलेन सहस्रशीर्ष्णा रूपेण बद्धनुतिसिद्धगणावृतेन प्रादुर्भवन्नचिरतोऽनुतिभिः प्रसन्नो दत्त्वात्मतत्त्वमनुगृह्य तिरोदतातम् त्वद्भक्तमौलिरतसोऽपि च लक्ष्यलक्ष्यम् वर्षाणि हर्षलमना भवनेषु कामम् सङ्गापयन् गुणगणं तव सुन्दरीभिः सङ्गातिरेकरहितो ललितं चचारम् अत्यन्तसङ्गविलयाय भवत्प्रणुन्नो नूनं सरोप्य गिरिमाप्यमहः समाजे निःशङ्कमङ्ककृतवल्लभमङ्गजारिम् तं शङ्करं परिहसन्मयाभिषेशे निःसम्भ्रमस्त्वयमयाचितशापमोक्षो वृत्रासुरत्वमुपगम्य सुरेन्द्रयोधी भक्त्यात्मतत्त्वकथनैः समरे विचित्रम् शत्रोरपि भ्रममपास्य गतः पदन्ते त्वस्सेवनेन दितिरिन्द्रवदोऽध्यदापि तां प्रत्युतेन्द्रसुहृदो मरुतोऽभिरेभे दुष्टाशयेऽपि शुभदैव भवन्निषेवा तत्तादृशस्त्वमवमां पवनालयेश तत्तादृशस्त्वमवमां पवनालयेश।